षष्ठोऽध्यायः चतुर्थः पादः कल्याणी आम् महोदय। सॉरी थलिचसेटी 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 त्रिफलभजत्रपश्च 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 राधोहिंसायाम् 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 वाज्रभ्रमुत्रसाम् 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 फणाञ्च सप्तानाम् फणाञ्च सप्तानाम् फणाञ्च सप्तानाम् नशसददवादिगुणानाम् न शसददवादिगुणानाम् न शसददवादिगुणानाम् अर्वणस्त्रसावनयः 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 वन मघवाबहुलम् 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 भस्य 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 पादस्पत् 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 वसोसम्प्रसारणम् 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 वाह ऊठ वाह ऊठ वाह ऊठ स्वयुवमघो नाम तद्धिते स्वयुवमघो नाम तद्धिते स्वयुवमघो नाम तद्धिते अल्लोपो नः अल्लोपो नः अल्लोपो नः शपूर्वहन्धृतराज्ञामणि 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 विभाषानिष्योः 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 न संयोगाद्वमन्तात् न संयोगाद्वमन्तात् न संयोगाद्वमन्तात् अचः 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 उद ईत् उद ईत् उद ईत् आतो धातोः आतो धातोः आतो धातोः मन्त्रेष्वाङ्ग्यादेरात्मनः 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 त्रिविंशतेर्डिति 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 तेः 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 नस्तद्धिते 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 अन्हष्टकोरेव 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 ओर्गुणः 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 ढे लोपोकद्रुवाः ढे लोपोकद्रुवाः ढे लोपोकद्रुवाः यस्येति च यस्येति च यस्येति च सूर्यतिष्यागस्त्यमस्त्यानमत्स्यानां च उपधायाः सूर्यतिष्यागस्त्यमत्स्यानां च मत्स्यानां य उपधायाः सूर्यतिष्यागस्त्यमत्स्यानां य उपधायाः हलस्तद्धितस्य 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 आपत्यस्य च तद्धिते नाति आपत्यस्य च तद्धिते नाति आपत्यस्य च तद्धिते नाति यच्व्योश्च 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 बिल्वकादिभ्यश्चस्य लुक् बिल्वकादिभ्यश्चस्य लुक्
बिल्वकादिभ्यश्च स्यलुक् तुरिष्ठे यमे यस्सु तुरिष्ठे मे यस्सु तुरिष्ठे मे यस्सु तेहे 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 थूल दूर युवा ह्रस्वद् क्षिप्रक्षुद्राणाम् स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्राणाम् स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्राणाम् यणादि परम पूर्वस्य च गुणः यणादि परम पूर्वस्य च गुणः यणादि परम पूर्वस्य च गुणः प्रिय स्थिर स्फिर उरु बहुल प्रिय स्थिर स्फिर उरु बहुल प्रिय स्थिर स्फिर उरु बहुल गुरु वृद्ध त्रिप दीर्घ गुरु वृद्ध त्रिप दीर्घ गुरु वृद्ध त्रिप दीर्घ वृंदारकाणां प्रस्थस्थ वृंदारकाणां प्रस्थस्थ वृंदारकाणां प्रस्थस्थ वर्बं हि कर वर्षि वर्बं हि गर वर्षि वर्बं हि गर वर्षि त्रप्द्राघि वृंदाः त्रप्द्राघि वृंदाः त्रप्द्राघि वृंदाः बहोर्लोपो भूच बहोः बहोर्लोपो भूच बहो बहोर्लोपो भूच बहोः बहोर्लोपो भूच बहोः बहोर्लोपो भूच बहोः इष्टस्य विट् च इष्टस्य इट् च इष्टस्य विट् च इष्टस्य विट् च ज्यादादीयसः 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 ऋतो हलादेर् लघोः ऋतो हलादेर् लघोः ऋतो हलादेर् लघोः धन्यवादाः धन्यवादाः।